गावो अग्मन्नुत भद्रमक्रन् सीदन्तु गोष्ठेरणयन्त्वस्मे प्रजापतिः पुरुरूपा इह स्युः इन्द्राय पूर्वीरुषसो दुहानाः इन्द्रो यज्वने प्रणते च शिक्षति उपे ददाति न स्वं मुषायति भूजो भूजो रगिमिदस्य वर्धयन्ने अभिन्ने खिल्ले निदधाति देवयुं नता नशन्ति न दभाति तस्करः नैना अमित्रो व्यथिरादधर्षति देवागश्च जाभिर्यजते ददाति च ज्योगित्ताभिः स च ते गो पर्वा रेणुककाटो अश्नुते न सग्स्कृतत्रमुपजन्ति ता अभि उरुगाजमभजन्तस्य ता अनु गावो मर्त्यस्य विचरन्ति यज्वनः गावो भगो गाव इन्द्रो मे अच्छात् गावः सोमस्य प्रथमस्य भक्षः इमा या गावः स जना स इन्द्रः इच्छामि धृदा मनसा चिदिन्द्रम् योजं गावो मे दगथा कृशञ्चित् अश्लीला बृहद्वो वयमुच्यते सभासु प्रजावते सूजवसगं रिषन्ति।